Satya Parakrama, Nimisho Nimisha Satya Vajasa.
Siddhi Sadhana, Vishagi Vishabho Vishnurjya Varma Vishodara, Vanta Novarta Manasya Vimitya Siddhi Sadhana, Sujo Dukta Bhavadvi Vimitya Vaso Vaso, Taita Rupo Mrihat Bhuva Siddhi Vishya Prakasana, Oja Sejo Vidara Prakasa Mahadhanana, Vrta Svashta Sharo Mantra Samyam Sulbhaskara Dhyuligi, Amritam Sudbhavo Bhavnu Sasaminjo Sureshwaraha Aushadam Jagadas Sedhu Satya Dharma Haratamaha Bhuga Bhavya Bhavannada Pavana Pavano Naraha Kama Kama Vittanta Kama Kama Pyada Prabhu Vigavidhi Bhavarato Naiva Mayo Mahasadana Atishyo Vyakta Rubasya Sarasadhitanam Yajit Ishto Vishishta Srishtesha Sikandi Namisho Vishaha Krodaha Krodha Gritvatta Vishwa Bahur Manidaraha Achyuta Pradida Prana Prana Doha Samanjaha Avamitira Dishrana Avaranata Pradishthiraha Sanda Skanda Daro Duryo Varado Vayu Vahanaha Vasudevo Brihatmanu Hadi Deva Purandaraha Ashoka Starana Stara Shura Shauri Janeshwaraha Anupura Sadavarta Padmi Padma Nivekshanaha Padma Nabodha Vindaksha Padma Garga Sharira Rudra Mahatiru Do Vridhatma Mahashoka Pratkajaha Atula Sarabho Bhima Samaye Nyo Havir Hari Sarva Rakshana Rakshanyo Rashmi Mahamudhizdeha Vikshara Yo Mahu Neyo Kamodara Sanaha Amitadaro Vishramo Vishvadakshinaha Vistarastavarastanu Pramanam Bijamavyayam Arto Narto Mahakosho Mahabogo Mahadhanaha Anirvindasta Vishnobo Dharma Yubo Mahamagaha Nakshatraneve Nakshatrishamashama Samiranaha Yajna Idyona Yajna Kridusatram Satangatihi Sarvadashri Vipuntatma Sarvanyo Jnana Muttamam Sudhadasu Basushma Sukosha Sudhadasu Durdat Mano Haroji Katrodo Viraha Murvijaranaha Swapana Savaso Vyaki Naikatma Yaita Karma Kritat Vatsaro Vatsaro Vatsi Ardhagar Bodha Ishwaraha Dharma Guptarma Guptarmi Sarakshara Maksharam Aminata Sarakshan Sarvidata Vidarakshanaha Gavaskineri Sarvastra Srimho Bhuda Maheshwaraha Adidevo Mahadevo Devesho Deva Vritguruhu Uttara Gopa Dirgopta Jnana Kamya Puradhanaha Sarira Bhuta Vritgopta Kavitro Bhuvidarshanaha Soma Bhonda Vassoma Purujit Purushaktamaha Vinayo De Satya Santo Dasara Satvadampatini Jeevo Vinay Dasakshi Mukunto Vita Vikramaha Ambo Nidhiranandatma Mahotan Shayom Takaha Ajo Mahana Swapapyo Jita Mikta Pramodhanaha Ananda Onanda Onanda Satya Dharmadri Vikramaha Maharshi Kari Acharya Kudanyo Medini Padini Kripadastra Sahayaksho Mahasimita Kudanakrita Mahaparabho Govinda Sushena Kanakangati Gubhyo Abhiro Kanano Gupta Chakra Gadadaraha Veda Swamgo Sanyasa Krishna Shanto Nishta Shanti Parayanam
Suanga sani da sreshta pumuda kumare sehe Gohi do goka te goka chapa shorja priya hai Anivati ne vrtatma samsheta shemadishya hai Shri Vatsa Vatsa Shri Vatsa Shri Vatsa Shri Madambara hai Shri Dha Shri Dha Shri Vatsa Shri Madhi Shri Madambara hai Swasti Bhuk Swasti Darshanah Aravagra Kundari Chakri Ipram Yodhita Sasanah Saptadika Sapta Sahasitira Sarvalitarah Akhrura Presharo Daksho Dakshina Akshanamsarah Vipata Modi Dabaya Punya Shavanakitanah Uttaranodhu Shriya Punyodhu Sopranasanah
पर्यवस्थितः अनन्तरूपो नन्दश्री चिदमन्युर्भयावहः सकलश्लोकमिलिदात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुधीरो रुचिरापदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयोदारा पुष्पः सप्रजागरः पूर्वः सप्तदासार प्राणतः प्रणवःपणः प्रमाणम् प्राणनिलय प्राणवृत् प्राणजीवनः तत्त्वम् तत्त्वविवेकात्मा जन्म मृत्युधरादिकः भूतः स्वस्तदस्तार सविता प्रपितामहः यज्ञो यज्ञभृतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञभृत्यज्ञे यज्ञभुङ्गयज्ञसाधनः यज्ञाकृत्यज्ञभुज्ञमन्नमन्नादयेव च आत्मयोनिस्वयम् जातो वैकानः सामकायनः देवकीनन्दनः स्रष्टा श्रीकर्पापनासनः श्रीमानारायणो विष्णु वासुदेवो विरक्षतु मनमाली करीशाङ्गी सङ्गी चक्रीशनन्दकी श्रीमानारायणो विष्णु वासुदेवो विरक्षतु मनमाली करीशाङ्गी सङ्गी चक्रीशनन्दकी श्रीमानारायणो विष्णु वासुदेवो विरक्षतु श्रीवासुदेवो विरक्षतु ॐ नमः इति कीर्तनीयस्य केशवस्य महात्मनः नाम्नाम् सहस्रम् दिव्यानाम् अशेषेण प्रकीर्तितम् एकमश्रुयानिव्यम् यस्याभिपरीर्तयेत् नाशुभम् प्राप्नुयात् किञ्चित् सोमुद्रेण समानः वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्योधनसमृतस्य शूद्रसुखमवाप्नुयात् धर्मान्ती प्राप्नुयात् धर्मम् अर्थान्ती चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजाती चाप्नुयात् प्रजा भक्तिमानय सर्वोदाय श्रीसत्तरमानसः सहस्रवासुदेवस्य नाम्नामेन प्रकीर्तयेत् यशरासौलिबुलनाधिकारान्यदेव च असरां सेवाप्नोति श्रेयम् प्राप्नोति उत्तमम् नवयम् क्वचिदाप्नोति वीर्यम् तेजस्य विन्दति भवद्देवो लिङ्गिमान् फलरूपगुणान्वितः रोगातो मुच्यते रोगात् भक्तो मुच्येदवन्दनात् भयानुच्छेदभीतस्तु मुच्छेदापन्नापदः दुर्गा निधिदस्यासु पुरुषः पुरुषोत्तमम् सुवर्णनाम सहस्येन नित्यम् भक्तिसमन्वितः वासुदेवास्यो वासुदेव परायणः सर्वपापनिशुद्धात्मा यादि ब्रह्मसनातनम् न वासुदेव भक्तानाम् अशुभम् विद्यते क्वचित् जन्म मृत्युधरा व्याधि वयम् नैवोपजायते इमम् सर्वमदीयाय श्रद्धा भक्तिसमन्वितः युगेदात्मसुखशान्ति श्रीकृतिस्मृतिकीर्तिभिः न क्रोधो न समाचर्यम् न लोभो नासुभामतिः भवन्तीकृतपुण्यानाम् भक्तानाम् पुरुषोत्तमे यौषसन्द्रार्पनक्षत्रा पङ्क्तिसो पूर्णभोगतिः वासुदेवस्य वीर्येण विद्रुतानि महात्मनः ससुरासुरगन्धर्वम् सयक्षोरगराक्षसम् जगत्सवसे वर्तदेहम् कृष्णस्य ससरासरम् इन्द्रियाणि मनोबुद्धिः सर्वम् तेजोबलम् कृतिः वासुदेवान्मान्याक्षेत्रम् क्षेत्रज्ञ एव च सर्वागमानामाचारप्रथमम् परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयपि धर्मो देवा महाभूतानि जातवः जङ्गमाजङ्गमम् देहम् जगन्नारायणोद्भवम् योगगुणानम् ददासाम्यम् विद्या शिल्पादि कर्म च वेदाशास्त्राणि विज्ञानम् एतत्सर्वम् जनातनात् एवो विष्णुर्भूतम् कृतम् भूतान्यमेव च त्रिलोकान्याच्च भूतात्मा मुन्ते विश्वभोगव्ययः इमम् सर्वम् भगवतो विष्णो व्यासेन कीर्तितम् पठेतै चेत् पुरुषः श्रेयम् प्राप्तुम् सुखानि च विश्वेश्वरमजम् देवम् जगतः प्रभुमव्ययम् भजन्ते पुष्कराक्षम् नदे यान्ति पराभवम् नदे यान्ति पराभवो ॐ नमः इति अर्जुनोवाच परमभद्रविशालाक्ष पद्मनाभस्योत्तम भक्तानाम् रक्तानाम् राधा भवजनातन श्रीभगवान् उवाच यो माम् नाम सहस्येन सोऽयमिच्छति माणव सोपमेकेन श्लोकेन सुत एव न संशयः
पृच्छाम्यहं प्रभो श्रीश्वर उवाच श्री राम राम रामेति हमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वराणने श्री राम राम रामेति हमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वराणने श्री राम राम रामेति हमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वराणने श्री राम राम वराणने ओम नमः इति ब्रह्मो वाच नमो सुमन्ताय सहस्रमूर्तये Thank you.
இதை சாப்பிட்டுருவோம், சாப்பிட்டு ஒரு 2 நிமிஷம் அப்படியே இருந்துட்டு திருப்பி வாங்க.